ब्रह्मश्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ह्यः अस्माभिः एवम् आरब्धमासीत्। किञ्चित् तं विषयं पुनः उपक्रम्य वदामि। नीलो घटः इत्यत्र अभेदान्वयबोधः दृष्टः। द्रव्यं घटः इत्यत्र अभेदान्वयबोधः दृष्टः। तत्र स्वसमाने विभक्तिकत्वं वर्तते, अतः तत्र अभेदान्वयबोधः जायते। तर्हि इदानीं घटो घटः इत्यत्र अभेदान्वयबोधः कुतो न जायते इति प्रश्नः अस्ति। तदा उच्यते अभेदान्वयबोधश्च विरूपोपस्थितयोः एव। यत्र विभिन्नाभ्यां रूपाभ्याम् उद्देश्य विधेयोः उपस्थितिर्जायते तत्रैव अभेदान्वयबोधो भवति। यत्र समानाभ्यां रूपाभ्याम् उपस्थितिर्भवति तत्र तु न भवेत्, अभेदान्वयबोधो न भवेत्, भेदान्वयबोधस्तु भवेदेव। तत्र उदाहरणानि भट्टाचार्यैः उक्तानि। घटो घटः दण्डवान् दण्डवान् एवं पाकं पचति। दण्डवान् दण्डवान् एतावत्पर्यन्तं यः आगतं, पाकं पचति। पाकं पचति इत्यत्रापि पाकं पचति इत्यत्रापि धात्वर्थे पाके पाकपदार्थस्य अभेदेन अन्वयो न भवति, समानरूपेण उपस्थितत्वात्। अत्र एवम् उच्यते अथ इत्यनेन अथ तत् प्रयोजकसमानविभक्तिकत्वादेः सत्त्वात् कथं न तादृशान्वयबोधः। नाम शाब्दबोधं प्रति यानि कारणानि क्लुप्तानि सन्ति तानि कारणानि अत्र सन्ति एव। पदजन्यपदार्थोपस्थितिर्वर्तते, समानविभक्तिकत्वं वर्तते, योग्यताज्ञानं वर्तते, अन्य नाम आकाङ्क्षादिकं सर्वं वर्तते। तर्हि अत्र कुतः तादृशबोधो न जायते। तदा उच्यते अथ तत् प्रयोजकसमानविभक्तिकत्वादेः सत्त्वात् कथं न तादृशान्वयबोधः। अत्र आहुः यादृशं फलं क्वचित् प्रसिद्ध्यति तादृशस्यैव आपत्तिः सम्भवति कृत्तसामग्रीबलात्। इदानीं घटो घटः इत्यत्र समानविभक्तिकस्थले अभेदेन अन्वयबोधः आपादयितुमपि न शक्यते इति उच्यते। यतोहि यत्र आपादकस्य प्रसिद्धिर्भवेत् तत्रैव एवं यत्र आपाद्यं प्रसिद्धं तत्र वा न, यत्र आपादकं भवति तत्रैव खलु आपाद्यस्य प्रसिद्धिः। प्रकृते समानविभक्तिकत्वादिकं सर्वम् अस्ति चेदपि अस्य एतादृशबोधः क्वचित् न प्रसिद्धः। अतः अत्र तावता क्लुप्तसामग्री अस्ति इति कृत्वा तादृशबोधः आपादयितुं न शक्यते। सामान्यः विषयः, यादृशं फलं क्वचित् प्रसिद्ध्यति तादृशस्यैव आपत्तिः सम्भवति क्लुप्तसामग्रीबलात्। यादृशं च सर्वथैव अप्रसिद्धं तादृशस्य च आपादकः अप्रसिद्धेः आपत्तिः अशक्यैव। यत् यादृशं फलम् अप्रसिद्धम्, इदानीं घटो घटः इत्यत्र अभेदान्वयबोधः अप्रसिद्धः वर्तते।
अतः अत्र एतादृशबोधः आपादयितुं न शक्यते। घटत्वाद्यवच्छिन्न विशेष्यताक अभेद संसर्गक घटत्वाद्यवच्छिन्न प्रकारक शाब्दबोधस्य क्वचिदपि अनुदया कथं तदापत्तिः। द्रव्यं घट इत्यत्र द्रव्यत्वावच्छिन्न विशेष्यता निरूपित अभेद संबंधावच्छिन्न घटत्वावच्छिन्न प्रकारता निरूपकः शाब्दबोधः प्रसिद्धः। अतः तत्र समानविभक्तिकत्वं वर्तते, सामग्री वर्तते इति कृत्वा द्रव्यं घट इत्यत्र अभेद संसर्गकः शाब्दबोधः जायते। एतादृश घटत्वावच्छिन्न प्रकारकः घटत्वावच्छिन्न विशेषकः अभेद संसर्गकः शाब्दबोधः न प्रसिद्धः। अतः तस्य सामग्री बलात् आपादनमपि न सम्भवति। छात्राः केचन मध्ये वदन्ति चेत् सम्यक् भवति। अद्य सैकतोऽपि नास्ति इति भाति। अस्ति सैकतः। आमां वीडियो ऑन करोतु भवान्। किं गृहीतं? सामान्यः विषयः अस्ति इति वदति चेत् सम्यक् भवति। आम्, अत्र घटो घटः इत्यत्र इत्थं प्रश्नः क्रियते यत् समानविभक्तिकत्वादिकम् अस्ति, तथापि कथं तादृशः अभेदान्वयबोधः न भवति। तत्र उत्तरम् उच्यते, यादृशं फलं क्वचित् प्रसिद्धमस्ति तादृशस्य एव आपत्तिः सम्भवति। किन्तु घटो घटः इत्यत्र घटत्वावच्छिन्न प्रकारकः अभेद संसर्गकः घटत्वावच्छिन्न विशेषकः यः बोधः तादृशं क्वचित् प्रसिद्धं नास्ति इत्यतः तत्र समानविभक्तिकत्वादि सत्त्वेपि तादृश अभेदान्वयबोधः न भवति। सम्यक् उच्यते। इदानीम् अत्रापि प्रसिद्धिः सम्पाद्यते। तत्र अत्र व्युत्पत्तिवादे वर्तते, अन्यथा भट्टाचार्येण एकत्र उक्तम् अन्वय अवयवग्रन्थेऽपि नवीनमते विधेयांशे अधिकावगाही बोधः अङ्गीक्रियते एतादृशस्तरे। यथा घटो नीलघटः, घटः उद्देश्यः अभेदेन तत्र नीलघटः भासते। तर्हि उद्देश्यतावच्छेदकं घटत्वं, विधेयतावच्छेदककुक्षावपि घटत्वं प्रविष्टं, किन्तु घटे तत्र नीलत्वरूपधर्मः अधिकः भासते। अतः यत्र अधिकः धर्मः विधेयकुक्षौ भासते तत्र एतादृश अभेदान्वयबोधः अङ्गीकर्तुं शक्यते। अतः बोधस्य प्रसिद्धिरेकत्र आगता। घटत्वावच्छिन्न प्रकारता निरूपित नाम नीलघटत्वावच्छिन्न प्रकारता निरूपित घटत्वावच्छिन्न विशेष्यताकः अभेद संसर्गकः बोधः अन्यत्र प्रसिद्धः। स एव बोधः घटो घटः इत्यस्मात् वाक्यात् कुतो न जायते इति प्रश्नः पुनः अत्र प्रश्नः उपतिष्ठते। अतः घटो नीलघटः, दण्डवान् रक्तदण्डवान्, दण्डवान् उद्देश्यं रक्तदण्डवत्वं विधेयम् अथवा अभेदेन रक्तदण्डः विधेयः। तादृश इत्यादौ तादृशशाब्दबोधस्य प्रसिद्धिः विधेयकोटौ अधिकावगाहिनः शाब्दबोधस्य नवीनैः स्वीकारात् इति चेत् तर्हि घटाद्यंशे विशेषणतावच्छेदकविधया नीलादिभाननियामक नीलाद्युपस्थिति तात्पर्यज्ञान विशेषादिघटितैव सामग्री घटत्वावच्छिन्न विशेषक नीलघटत्वावच्छिन्न प्रकारक अभेदान्वयबोध प्रयोजिका वाच्या। यथा प्रश्नः वर्तते तथैव समाधानम्। घटो नीलघटः इत्यत्र शाब्दबोधः जायते। तर्हि घटो घट इत्यत्र या सामग्री वर्तते किं सैव सामग्री घटो नीलघट इत्यत्र अस्ति वा? न। एवं खलु? तथा सामग्री नास्ति। कथं नास्ति? तत्र नीलाद्युपस्थापिका सामग्री अपि वर्तते। घटोपस्थापकं घटपदं वर्तते, तथैव नीलाद्युपस्थापकं नीलपदमपि वर्तते। दण्डवान् रक्तदण्डवान् इत्यत्रापि दण्डे
रक्तत्वोपस्थापकं रक्त इति पदमपि वर्तते, तात्पर्यज्ञानं वर्तते। किं दण्डवती अभेदेन रक्तदण्डत्वावच्छिन्न अथवा रक्तदण्डावच्छिन्न प्रकारताशाली अभेद संबंधावगाही शाब्दोधो भवतु। इदं पदम् एतादृश बोधेच्छया उच्चरितम्, एतादृश तात्पर्यज्ञानमपि भवति। अतः तत्र सामग्री अपि अतिरिक्ता वर्तते। सा सामग्री तत्र अस्ति इति कृत्वा तत्र बोधः जायते, अत्र तु सा सामग्री पुनर्नास्ति। नीलादि उपस्थापक पदसमभिव्याहारो नास्ति, अतः अत्र शाब्दबोधो न जायते। एवं खलु साकेत किं सैकत गृहीतम्? आम्, अत्र उच्यते घटो नीलघटः इति वाक्यमस्ति। तत्र घटत्वावच्छिन्न विशेष्यता कः, नीलघटत्वावच्छिन्नप्रकारकः, अभेदसंसर्गकः बोधः भवति। तर्हि अत्रापि घटत्वं विशेष्यताकोटौ प्रकारताकोटौ च वर्तते। तथापि अत्र यथा अभेदसंसर्गकः बोधो भवति तथा घटो घटः इत्यत्रापि अस्तु, यतोहि अत्रापि घटत्वं विशेष्यताकोटौ प्रकारताकोटौ च अस्ति इति। छेदककोटो इति वर्तते। आम्, विशेष्यतावच्छेदककोटौ प्रकारतावच्छेदककोटौ च वर्तते इति तत्र अयम् आक्षेपः क्रियते। तत्र इदं समाधानम् उक्तं यत् अत्र घटो घटः इतिवत् घटो नीलघटः इत्यत्र नीलम् इति अधिका सामग्री अस्ति। अधिकायाः सामग्र्याः उपस्थितिः अत्र अस्ति। अतः अत्र यथा अभेदसंसर्गकः बोधो भवति तद्वत् नीलो घटः इत्यत्र न स्यात् इति तावत्। एवम् एवम्। तर्हि घटाद्यविशेषणतावच्छेदे विद्या नीलादिभाननियामक नीलाद्युपस्थिति तात्पर्यान्यान् विशेषादिघटितैव सामग्री घटत्वावच्छिन्न विशेषक नीलघटत्वावच्छिन्न प्रकारक अभेदान्वयबोध प्रयोजिका वाच्या तदभावादेव घटो घट इत्यादिषु न तादृशब्दो बोधावति इति केचित्। अथ द्रव्यत्वादौ धर्मितावच्छेदकता संबंधेन प्रसिद्धस्य शुद्धघटत्वावद्यवच्छिन्न प्रकारक अभेदान्वय बोधस्य घटत्वादौ आपत्ति संभवात्। पुनः आपादनं क्रियते। अयं विषयः भवतां कृते प्रायः नूतनः स्यात्। अस्माभिः सकृत् दिनकर्यादौ अयं विषयः चिन्त्यते। अत्र विषयद्वयं चिन्तनीयं भवति। एकं तु ज्ञानानां दिनकर्यादौ शब्दखण्डे अथवा अन्यत्र अन्यत्र अस्ति? शब्दखण्डे एव अस्ति। बाधग्रन्थे एकत्र उच्यते, तत्र ग्रन्थे तु नास्ति शब्दशः, किन्तु तादृशस्थले अस्माभिः पाठ्यते। बाधग्रन्थे एकत्र लौकिकसन्निकर्षजन्यसंशयः क्वापि न स्यात् इति चेत् ओम् इत्यादि ग्रन्थात् प्राक् तादृशविषयः ईषत् चिन्त्यते। तत्र विषयद्वयम् अत्र ज्ञातव्यं भवति। एकं तु आत्मनिष्ठप्रत्यासत्याकार्यकारणभावः ज्ञानानां भवति। यथा उदाहरणं पश्यामश्चेत् समवायेन परामर्शः समवायेन अनुमितिं जनयति। आत्मनि समवायेन पदार्थोपस्थ्यादि सामग्री समवायेन शाब्दबोधं जनयति। समवायेन योग्यताज्ञानं समवायेन शाब्दबोधं जनयति। द्वितीयं विषयनिष्ठप्रत्यासत्या। विषयनिष्ठप्रत्यासत्या यथा अनुमितिस्थले वह्निव्याप्य धूमवान् अयम् इत्याकारकः यः परामर्शः सः तादृशे पर्वते वर्तते इति कृत्वा विशेषता संबंधेन पर्वते वर्तते, अतः पर्वते विशेषता संबंधेन अनुमितिर्जायते। एवं खलु सैकत? आम्, अयं विषयः पूर्वं न पठितः अस्ति। नाम वह्निव्याप्य धूमान् पर्वतः इति विषयता सम्बन्धेन
नाम ज्ञानं यथा समवायेन आत्मनि स्थित्वा समवायेन स्वीयं कार्यं जनयति। परामर्शः आत्मनि समवायेन स्थित्वा समवायेन अनुमितिं जनयति। इतोपि एकम् उदाहरणं वदामि चेत् अनुभवः स्मरणं जनयति। तर्हि अनुभवः समवायेन आत्मनि स्थित्वा समवायेन स्मरणं जनयति। इदं तु ज्ञायते भवता? अत्र क्लेशः नास्ति खलु? नास्ति। अत्र विषयनिष्ठप्रत्यासत्या इत्थं ज्ञातव्यम्। अनुभवः घटविषयकः, पटविषयकं स्मरणं जायते वा? घटविषय जायते वा? न जायते। न जायते। घटविषयक अनुभवश्चेत् घटविषयकमेव स्मरणं जनयति। तर्हि कोऽर्थः? अनुभवः विषयतासम्बन्धेन घटे वर्तते, अतः विषयतासम्बन्धेन घटे स्मृतिं जनयति, न तु पटे। प्रत्यासत्तिर्नाम आत्मनिष्ठ प्रत्यासत्तिः विषयनिष्ठ प्रत्यासत्तिः इत्युक्तौ अत्र कार्यकारणयोः सामानाधिकरण्यं द्रष्टव्यम्। समवायस्थले भवता कार्यकारणयोः सामानाधिकरण्यं दृश्यते, तद्वदेव समवायस्य स्थाने केवलं विषयतासम्बन्धं स्थापयति। तर्हि घटविषयकः अनुभवः विषयतासम्बन्धेन कुत्र भवति? घटे घटे भवति। स्मरणं विषयतासम्बन्धेन कुत्र उत्पद्यते? घटे घटे उत्पद्यते। पदार्थोपस्थितिः शाब्दबोधस्थले सर्वान् एकवारं दर्शयामि। भवता घटपदम् उच्चरितं, तर्हि शक्तिज्ञानं विषयतासम्बन्धेन कुत्र भवति? घटे भवति। घटे। अतः पदार्थोपस्थितिरपि विषयतासम्बन्धेन कुत्र भवेत्? घटे एव भवेत्। घटे। शाब्दबोधोपि विषयतासम्बन्धेन कुत्र भवेत्? घटे एव। घटे एव भवेत्। अयं विषयनिष्ठप्रत्यासत्या जायमानः कार्यकारणभावः। अत्र अस्माभिः सामान्यतः विषयतामादाय कार्यकारणभावः दृष्टः। विषयता विशेषमादाय अपि कार्यकारणभावो भवति। यथा नीलघटः अथवा नीलो घटः इति वाक्यं स्वीकुर्मः। नीलो घटः इत्यस्मात् वाक्यात् भवताम् आदौ पदार्थोपस्थितिर्जायते। नीलविषयिणी उपस्थितिः, घटविषयिणी उपस्थितिः। तर्हि घटविषयिणी उपस्थितिः, तादृश उपस्थित्यनन्तरं शाब्दबोधः जातः, नीलो घट इत्याकारः। एवं खलु? इदानीं घटत्वे घटे च उभयत्रापि पदार्थोपस्थितिः विषयतासम्बन्धेन अस्ति। घटेपि अस्ति, घटत्वेपि अस्ति। अस्ति खलु? आम् अस्ति। घटे विशेष्यतासम्बन्धेन, घटत्वे प्रकारतासम्बन्धेन। तर्हि शाब्दबोधेपि वयं पश्यामश्चेत् शाब्दबोधोपि विशेष्यतासम्बन्धेन घटे जायते, प्रकारतासम्बन्धेन घटत्वे जायते। सामान्य विषय यथा विषयतामादाय कार्यकारणभावः, सेव अत्र विशेषता स्वीकृत अस्माभिः, विशेष्यतासम्बन्धेन प्रकारतासम्बन्धेन च कार्यकारणभावः अत्र सम्पादितः। इतोपि अग्रे गच्छामः। द्रव्यं घटः इति वाक्यम्। अत्र एतैः उच्यते धर्मितावच्छेदकतासम्बन्धेन शाब्दबोधः। धर्मितावच्छेदकतासम्बन्धेन इदानीं द्रव्यं घटः इति वाक्यं प्रयुक्तं।
तर्हि तस्मात् वाक्यात् द्रव्यपदात् द्रव्यस्य उपस्थितिः घटपदात् घटस्य उपस्थितिः अनन्तरं शाब्दबोधः पूर्वोक्तरीत्या घटे द्रव्ये घटत्वे द्रव्यत्वे च जायते विशेषता संबंधेन प्रकारता संबंधेन प्रकारता संबंधेन घटत्वे विशेषता संबंधेन घटे पुनः प्रकारता संबंधेन द्रव्यत्वे विशेषता संबंधेन घटे संसर्गता संबंधेन च अभेद संसर्गे अयं शाब्दबोधः उत्पद्यते स्पष्टमस्ति खलु आमिदं स्पष्टम् स्पष्टम् इदानीम् अत्र अयमेव शाब्दबोधः कीदृश इत्युक्तौ घटत्वावच्छिन्न प्रकार घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपकः शाब्दबोधः द्रव्यं विशेष्यं घटः प्रकारः तर्हि घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपकः अयं शाब्दबोधः विशेष्यता संबंधेन द्रव्ये विशेष्यतावच्छेदकता संबंधेन द्रव्यत्वे भवति एवं खलु आमां विशेष्यता द्रव्ये विशेष्यतावच्छेदकता द्रव्यत्वे इयं विशेष्यता एव धर्मिता पदेन व्यवह्रियते तर्हि अयं शाब्दबोधः नीलोघट इत्यस्मात् वाक्यात् पदार्थोपस्थितिर्जाता तर्हि यः शाब्दबोधः समवायसम्बन्धेन आत्मनि उत्पन्नः स एव शाब्दबोधः घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता सम्बन्धेन द्रव्यत्वे उत्पद्यते तदेव इदानीम् उच्यते अथ द्रव्यत्वादौ धर्मितावच्छेदकता संबंधेन प्रसिद्धस्य शुद्ध घटत्वाद्यवच्छिन्न प्रकारक अभेदान्वय बोधस्य घटत्वादौ आपत्ति संभवात् एवञ्च द्रव्यं घट इत्यत्र घटपदात् घटस्य उपस्थितिः द्रव्यस्य उपस्थितिर्वर्तते तत्र घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपकः शाब्दबोधः सः कुत्र प्रसिद्धः कुत्र उत्पन्नः सः आत्मनि समवाये उत्पन्नः स एव शाब्दबोधः द्रव्यत्वेपि उत्पन्नः केन संबंधेन उत्पन्नः विशेष्यतावच्छेदक संबंधेन विशेष्यतावच्छेदकता संबंधेन विशेष्यतावच्छेदकं द्रव्यत्वम् आमां विशेष्यतावच्छेदकता संबंधेन विशेष्यतावच्छेदकता संबंधेन तर्हि तादृश शाब्दबोधः द्रव्यत्वे प्रसिद्धः पुनः वदामि एकवारं घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपकः शाब्दबोधः धर्मितावच्छेदकता संबंधेन अथवा विशेष्यतावच्छेदकता संबंधेन द्रव्यत्वे प्रसिद्धः स एव शाब्दबोधः अस्माभिः घटत्वे आपाद्यते एवं खलु द्रव्यत्वे प्रसिद्धस्य शाब्दबोधस्य घटत्वे आपत्तिः क्रियते एवञ्च सामग्री प्रसिद्धा तया सामग्र्यात् अत्र आपत्तिर्भवति अतः तादृश व्युत्पत्तिः स्वीकर्तव्या का व्युत्पत्ति इत्युक्ते अभेदान्वयबोधस्य विरूपोपस्थितयोरेव अन्यथा तादृश व्युत्पत्तेः स्वीकारस्य अपेक्षा नास्ति तादृशम् यदि प्रसिद्धं तर्हि नियमः कर्तव्यः नाम यत्र आपत्तिर्भवति तत्रैव नियमः कर्तव्यः अथ द्रव्यत्वादौ धर्मितावच्छेदकता संबंधेन प्रसिद्धस्य शुद्ध घटत्वाद्यवच्छिन्न प्रकारक अभेदान्वय बोधस्य घटत्वादौ आपत्ति संभवात् न च तत्र आपादका भावः अत्र विषयः यदि गृहीतश्चेत् अग्रे गच्छामः सैकत गृहीतम् आम् गृहीतमस्ति एतादृशं कार्यकारणभावं
स्वीकृत्य एव अग्रे विचारः प्रचलिष्यति। अतः अत्र भवतां स्पष्टता अपेक्षते। न च तत्र आपादका भावः। भो तत्रापि आपादकं नास्ति खलु इत्युक्तौ अस्ति। तात्पर्यज्ञानविशेषादिघटितायाः धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तदुत्पादनियामकसामग्र्याः एव आपादकत्वात्। सामग्री तात्पर्यज्ञान विषय सर्वत्र सामग्री आपादिका भवति। कार्यम् आपाद्यं सामग्री आपादिका। कार्यं व्यापकं भवति, सामग्री व्याप्या भवति। तर्हि तात्पर्यज्ञान विशेषादिघटिता सामग्री द्रव्यङ्घट इत्यत्र या सामग्री वर्तते सा सामग्री प्रकृतेऽपि वर्तते इति कृत्वा अत्रापि तादृशशाब्दबोधः भवेत्। तत्र कीदृशी सामग्री वर्तते? द्रव्यपदजन्य द्रव्योपस्थिति, आकांक्षाज्ञानं, योग्यताज्ञानं। योग्यताज्ञानम् अत्र प्रामुख्येन चिन्तनीयम् अस्माभिः, इतः परम् उपयोक्ष्यते। योग्यताज्ञानविषये भवता इदं ज्ञायते वा? यादृशः शाब्दबोधो भवति तादृशमेव योग्यताज्ञानं। बहु योग्यताज्ञानस्य एवं शाब्दबोधस्य भेदो न भवति। तद् न ज्ञायते, कृपया वदन्तु सर्वमपि। अत्र नीलो घटः इत्यत्र शाब्दो अत्र एवमस्ति, शाब्दबोधं प्रति योग्यताज्ञानं कारणम् एवं अयोग्यता इति एकः पक्षः, अयोग्यतानिश्चयः प्रतिबन्धकः तदभावः कारणम् इति एकः पक्षः। येषां मते सैकत आम् योग्यताज्ञानं कारणम् इति एकः पक्षः, अयोग्यतानिश्चयः प्रतिबन्धकः तदभावः कारणम् इति एकः पक्षः। उभयं वदामि। यथा नीलो घटः इत्यत्र भवतां योग्यताज्ञानं वर्तते, घटः अभेदसम्बन्धेन नीलवत्, नीलवान् क्षन्तव्यः, घटः अभेदसम्बन्धेन नीलवान् इत्याकारकं योग्यताज्ञानं। तादृशं योग्यताज्ञानं भवति चेत् अग्रिमक्षणे घटो नीलः इति शाब्दबोधः जायते। अत्र योग्यताज्ञानं घटविशेष्यकम् अभेदसंसर्गकं नीलप्रकारकम्। शाब्दबोधोऽपि अत्र जायमानः घटविशेष्यकः अभेदसंसर्गकः नीलप्रकारकः। द्वयोर्भेदो नास्ति, एवं खलु? घटो नील इत्येव योग्यताज्ञानं, शाब्दबोधोऽपि घटो नील इत्येव। तर्हि यदि अनयोर्भेदो न स्यात् तर्हि एकः क्लेशः, योग्यताज्ञानं पूर्वं जातमेव खलु, भवतां पदार्थोपस्थितेः अनन्तरं योग्यताज्ञानम् अपेक्षितम्, ततः परं शाब्दबोधः। तर्हि योग्यताज्ञानं यत् पूर्वं जातं तच्च शाब्दबोधसमानाकारकं, तर्हि ततः परं शाब्दबोधस्य पुनः अपेक्षा नास्ति। यद् ज्ञातव्यं तद् भवता ज्ञातमेव अस्ति। घटो नीलः इति भवतां ज्ञानं जातमेव अस्ति, नाम योग्यताज्ञानं तादृशमेव अस्ति। तर्हि पुनः शाब्दबोधस्य का अपेक्षा? शाब्दबोधस्य अपूर्वता नास्ति। प्रमा सर्वत्र अस्माकम् अपूर्वा अपेक्षते। अतः ईषद्भेदः कल्पनीयः। तदा उच्यते ज्ञानस्य आकारे तु भेदः कल्पयितुं न शक्यते। किं कर्तुं शक्यते अस्माभिः? योग्यताज्ञानं संशयनिश्चय साधारणं कारणं, शाब्दबोधस्तु निश्चयात्मकः एव इति स्वीक्रियते। घटो नीलः अथवा नीलो घटः इत्यस्मात् वाक्यात् जायमानः शाब्दबोधस्तु नीलो घट इत्येव, निश्चयात्मक एव। किन्तु योग्यताज्ञानं द्विविधं सम्भवति। घटः नीलो न वा, घटः नीलः, निश्चयात्मकं संशयात्मकम्।
अतः योग्यता ज्ञानम् उभयविधं कारणं यादृशं यत्किञ्चित् भवति चेत् अन्यत्र भवति चेत् शाब्दबोधः जायते। तस्मात् योग्यता ज्ञाने या कारणता वर्तते शाब्दबोधनिष्ठ कार्यता निरूपित कारणता तस्याः कारणतायाः अवच्छेदकं ज्ञानत्वं स्वीक्रियते। अत्र शाब्दबोधे कार्यतावच्छेदकं तु निश्चयत्वम् इति भेदः। एवञ्च नीलो घट इत्यत्र घटत्वावच्छिन्न विशेष्यता निरूपित अभेद संबंधावच्छिन्न नीलत्वावच्छिन्न प्रकारता निरूपकं योग्यता ज्ञानम घटत्वावच्छिन्न विशेष्यता निरूपित अभेद संबंधावच्छिन्न नीलत्वावच्छिन्न प्रकारताशाली निश्चयं जनयति इति कार्यकारणभावः वर्तते। एकवारं कार्यकारणभावं पुनः वदतु। नीलो घटः इत्याकारकः शाब्दबोधः, नीलो घटः इत्याकारकं योग्यता ज्ञानं। तर्हि विशेष्यः घटः नीलः प्रकारः उभयत्रापि। तर्हि घटत्वावच्छिन्न विशेष्यता निरूपित नीलत्व अभेद संबंधावच्छिन्न नीलत्वावच्छिन्न प्रकारताशाली शाब्दबोधं प्रति निश्चयं प्रति घटत्वावच्छिन्न विशेष्यता निरूपित अभेद संबंधावच्छिन्न नीलत्वावच्छिन्न प्रकारताशाली ज्ञानं कारणं। ज्ञानं नाम योग्यता ज्ञानम्। इयमेव योग्यता। यतोहि एक पदार्थे अपर पदार्थवत्वमेव खलु योग्यता। घट पदार्थे नील पदार्थवत्वं योग्यता। अस्माभिः तर्कसङ्ग्रहादौ इदमेव खलु पठितं, मुक्तावल्यादौ इदमेव पठितम्। एक पदार्थे अपर पदार्थवत्वं, पदार्थे तत्र तद्वत्ता, तस्मिन् पदार्थे तत् पदार्थवत्ता इत्येव अस्ति। तर्हि पदार्थवत्ता चेत् सम्बन्धः आगतः, पदार्थवत्वं केनचित् सम्बन्धेन। तर्हि कः सम्बन्धः? यः शाब्दबोधे विवक्षितः सम्बन्धः सेव सम्बन्धः ग्राह्यः भवति। अन्यस्तु सम्बन्धः ग्रहीतुं न शक्यते इत्युक्तौ तर्हि विवक्षितः शाब्दबोधो न भवेत्। भवतां योग्यता ज्ञानम् अन्यसम्बन्धविषयकं, शाब्दबोधः अन्यसम्बन्धविषयकः इति न भवति। अतः पदार्थे एकस्मिन् पदार्थे अपरपदार्थवत्वं तच्च विवक्षितसंसर्गेणैव इति चेत् शाब्दबोधाकारता आगत एव अस्ति। शाब्दबोधोऽपि एक पदार्थे अपरपदार्थसम्बन्धः भासते। भवतः व्युत्पत्तिवादे पठितं, शाब्दबोधे च अपर एक पदार्थे अपरपदार्थसंसर्गः भासते। तर्हि तस्मात् भेदः न सम्पादयितुं शक्यते, कार्यकारणभावे परं भेदः वर्तते। गृहीतं सैकत? आमां स्पष्टमस्ति? आम्। तर्हि तत्र नीलो द्रव्यं घटः इत्यत्र या सामग्री वर्तते द्रव्यत्वावच्छिन्न विशेष्यता निरूपिता, तत्र कथं योग्यता ज्ञानं द्रव्यं घट इत्यत्र भवान् वदतु। द्रव्यं घटः इत्यत्र कथं योग्यता ज्ञानं? तत् द्रव्यत्वावच्छिन्न विशेष्यता निरूपित अभेद संसर्गावच्छिन्न प्रकारता निरूपित प्रकारता निरूपक संसर्गावच्छिन्न घटत्वावच्छिन्न संसर्गावच्छिन्न घटत्वावच्छिन्न विशेष्यता न प्रकारता निरूपक शाब्दबोधं प्रति घटत्वावच्छिन्न प्रकारता निरूपित अभेद संसर्गावच्छिन्न द्रव्यत्वावच्छिन्न विशेष्यताशाली योग्यता ज्ञानं कारणम्। तर्हि घटो घट इत्यत्र
तत्रापि घटत्वावच्छिन्न तत्र तु अभेदसंसर्गः भवेत् वा? तत्रापि घटत्वावच्छिन्न विशेष्यता निरूपित अभेद संबंधावच्छिन्न प्रकारदाशनि योग्यता ज्ञानं कार्यम् तात्पर्य ज्ञानमपि एतादृशं घटपदम् अभेदेन अभेद संसर्गावच्छिन्न घटत्वावच्छिन्न प्रकारदाशालि बोधं जनयतु इति तात्पर्य ज्ञानम् आकांक्षा ज्ञानादिकं तु पूर्वदेव आम् तर्हि अत्र व्युत्पत्तिवादे सर्वत्र आकांक्षापि स्मर्तव्या भवति भट्टाचार्यः तस्मिन् स्थले आकांक्षां विभिन्नाम् आकांक्षां दर्शयति अतः आकांक्षायाः स्वरूपमपि अत्र स्मर्तव्यम् एवञ्च न च तत्र आपादका भावः तात्पर्यज्ञानविशेषादिघटितायाः धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तदुत्पादनियामकसामग्र्याः एव आपादकत्वात् नाम द्रव्यत्वादौ तदुत्पादनियामकसामग्री तदुत्पादनियामकसामग्री इत्युक्तौ घटत्वावच्छिन्न अभेदसम्बन्धावच्छिन्न प्रकारता शाली शाब्दबोधोत्पादिका सामग्री धर्मितावच्छेदकता सम्बन्धेन इदमेकवारं न गृहीतं न तदुत्पादक तात्पर्यज्ञान विशेषादिघटितायाः धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तदुत्पादनियामक सामग्र्याः एव आपादकत्वात् इत्युक्तौ या सामग्री द्रव्यत्वे घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधम् आपादयति इदं गृहीतम् एतादृश विशेषतावच्छेदकता संबंधेन शाब्दबोधम् आपादयति का सा सामग्री तात्पर्यज्ञान विशेष घटिता योग्यता ज्ञान घटिता सामग्री सा सामग्री घटो घट इत्यत्रापि वर्तते यः एवं वाक्यं प्रयुङ्क्ते घटो घट इति वाक्यं प्रयुङ्क्ते तस्य तात्पर्यं भवेत् एतादृशबोधो भवतु इति श्रोतापि कदाचित् एवं जानीयात् अस्य एवं तात्पर्यं वर्तते इति योग्यता ज्ञानम् एवम् आकाङ्क्षा तु इदानीं वादने क्लेशः वर्तते तस्मात् योग्यता ज्ञानं तु वर्तते तात्पर्यज्ञानं तु वर्तते अतः धर्मितावच्छेदकता सम्बन्धेन अन्यत्र प्रसिद्धः या शाब्दबोधः स शाब्दबोधः अत्र स्यात् घटत्वेपि स्यात् समानविभक्तिकत्वादेव सत्त्वात् समानविभक्तिकत्वमेव यदि अत्र आकाङ्क्षायाः स्वरूपं तर्हि सा आकाङ्क्षापि अत्र अस्ति एव एवं खलु नीलोघट इत्यत्र समानविभक्तिकत्वं सुसमानविभक्तिकत्वम् अपेक्षितं सा आकाङ्क्षा अत्रापि वर्तते तात्पर्यज्ञान विशेषादिघटितायाः धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तदुत्पादनियामक सामग्र्याः एव आपादकत्वात् न च धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तादृश अन्वयबोधोत्पत्ति प्रयोजिका द्रव्यपदजन्य द्रव्यत्वावच्छिन्न विशेष्यक उपस्थिति तदवच्छिन्न विशेष्यक योग्यता ज्ञानादिघटित सामग्री एव धर्मिता सामग्री एव प्रयोजिका सामग्री एव मया श्रुतं पठितं धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वादौ तादृशान्वयबोधोत्पत्ति प्रयोजिका द्रव्यपदजन्य द्रव्यत्वावच्छिन्न विशेष्यक उपस्थिति तदवच्छिन्न विशेषक योग्यता ज्ञानादि घटित सामग्री एव सामान्य विषयः अतिरिक्तं किमपि नास्ति अत्र यत्र द्रव्यं घट इत्यत्र धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्वे शाब्दबोधः जायते तत्र का सामग्री वर्तते द्रव्यपदजन्या द्रव्यत्वप्रकारिका उपस्थितिः द्रव्यम् इत्याकारिका उपस्थितिर्जायते एवं
द्रव्यं घटः इत्यत्र द्रव्यं घटः इत्याकारकयोगिता ज्ञानमपि वर्तते एवं खलु द्रव्यं घटः इत्याकारकं योग्यता ज्ञानम् अत्र विशिष्टतावच्छेदकं द्रव्यत्वं भवति अतः तदवच्छिन्न विशेषक योग्यता ज्ञानमिति उक्तम् उपस्थितौ तु एवं भवति पदेन यत्र पदार्थ उपस्थितिर्जायते द्रव्यपदार्थ द्रव्यस्य उपस्थितिर्जाता तत्र द्रव्यम् इत्येव उपस्थितिः तत्र द्रव्यविशेषविधया भासते द्रव्यत्वं प्रकारविधया भासते द्रव्यत्वस्य विशेषतावच्छेदकत्वं प्रकारतावच्छेदकत्वं वा न भवति द्रव्यम् इत्येव स्वरूपतः द्रव्यत्वं भासते द्रव्यं भासते प्रकारतापि निरवच्छिन्ना विशेषतापि निरवच्छिन्ना एवं योग्यता ज्ञानं यद् भवति तत्र तु द्रव्यत्वस्य अवच्छेदकत्वं सम्भवति द्रव्यं घटः इत्येव योग्यता ज्ञानम् एवं खलु सैकदा गृहीतम् आम् अतः द्रव्यपदजन्य द्रव्यपदजन्य द्रव्यत्व प्रकारक उपस्थितिः एवं द्रव्यत्वावच्छिन्न विशेषता निरूपित अभेद संबंधावच्छिन्न घटत्वावच्छिन्न प्रकारताशाली योग्यता ज्ञानम् तत्र अस्ति अतः तत्र शाब्दबोधः जायते द्रव्यं घट इत्याकारक शाब्दबोधः जायते अथवा एवं वक्तव्यं धर्मितावच्छेदकता संबंधेन घटत्वावच्छिन्न प्रकारता निरूपित विशेष्यतावच्छेदकता संबंधेन शाब्दबोधः द्रव्यत्वे जायते आम् एवं खलु तत् सामग्री अस्ति अतः तादृश विशेषतावच्छेदकता संबंधेन शाब्दबोधः द्रव्यत्वे जायते घटो घटः इत्यत्र तु सा सामग्री नास्ति यद् योग्यता ज्ञानं तत्र तादृशं योग्यता ज्ञानम् अत्र नास्ति द्रव्यपदजन्य पदार्थोपस्थितिर्नास्ति अतः अत्र कथं शाब्दबोधः जायते सर्वत्र किं भवति यत्र यत्र एतैः प्रसिद्धिः प्रदर्श्यते एकत्र पूर्वं दण्डवान् रक्तदण्डवान् इति दर्शितं ततः परं द्रव्यं घट इत्यत्र प्रदर्शितं पुनः धर्मितावच्छेदकता सम्बन्धेन द्रव्यं घट इत्यत्र प्रदर्शितम् एतावता त्रिवारम् अयं विषयश्चिन्तितः सर्वत्रापि प्रसिद्धं बोधमादाय प्रथमतः आपादनं परिहारस्तु कथं न सर्वत्रापि कश्चित् सामग्री विशेषः वर्तते यत्र यत्र इति प्रसिद्धि दर्श्यते अतिरिक्ता काचित् एका सामग्री भवति एकं कारणम् अतिरिक्तं भवति तत् कारणम् अत्र नास्ति अतः अत्र शाब्दबोधो न जायते गृहीतम् आम् न च धर्मितावच्छेदकता संबंधेन द्रव्यत्वादो तादृश अन्वयबोधोत्पत्ति प्रयोजका द्रव्यपदजन्य द्रव्यत्वावच्छिन्न विशेषकोपस्थिति तदवच्छिन्न विशेषक योग्यता ज्ञानाधिघटित सामग्री एव धर्मितावच्छेदकतायाः तत्कार्यतावच्छेदक संसर्गता विरहेपि द्रव्यत्वादिनिष्ठायाः तत्कार्यतावच्छेदक धर्मघटकत्वात् तादृश सामग्र्याश्च आत्मनिष्ठ प्रत्यासत्या द्रव्यत्वावच्छिन्न विशेषक घटत्वाद्यवच्छिन्न अभेद बुद्धिलत्वरूपसिगतावच्छिन्नोत्पत्तेरेव व्याप्यतया घटत्वादो धर्मितावच्छेदकता संबंधेन घटत्वावच्छिन्न अभेद बोधापादकत्वं न संभवति इति वाच्यम् सामान्य विषयः एवञ्च धर्मितावच्छेदकतायाः तत् कार्यतावच्छेदक संसर्गता विरहेपि अत्र यदि योग्यता ज्ञानं पदार्थोपस्थितिश्च भवता प्रदर्शिता तेषां कार्यतावच्छेदकं किं समवायेन तादृश द्रव्यविशेष घटप्रकारक शाब्दबोधः तर्हि कार्यतावच्छेदकं शाब्दबुद्धित्वं नाम एते आत्मनिष्ठ प्रत्यासत्यं मनसि निधाय अस्य कार्यतावच्छेदकत्वं नास्ति इति दर्शयन्ति धर्मितावच्छेदकतायाः किमुच्यते कार्यतावच्छेदक संसर्गता नास्ति इति उच्यते नाम धर्मितावच्छेदकतायाः तत् कार्यतावच्छेदक संसर्गता विरहेपि तत् कार्यतावच्छेदकता इत्युक्तौ पूर्वं या पदार्थोपस्थित्यादि रूपा सामग्री प्रदर्शिता तस्याः सामग्र्याः कार्यतावच्छेदक सम्बन्धः कः समवाय सम्बन्धः
कार्यतावच्छेदकं शाब्दबुद्धित्वरूपम् द्रव्यविशेष्य घटत्वावच्छिन्न प्रकारक शाब्दबुद्धित्वं कार्यतावच्छेदकं समवायश्च सम्बन्धः न तु धर्मितावच्छेदकता सम्बन्धः समवायेन उपस्थिति समवायेन शाब्दबोधं जनयति धर्मितावच्छेदकता सम्बन्धेन शाब्दबोधं जनयति इति न क्लुप्तः कार्यकारणभावः नाम आशयः कः धर्मितावच्छेदकता सम्बन्धेन शाब्दबोधः कश्चित् स्वीकर्तव्यः अयमपि कार्यकारणभावः स्वीकर्तव्यः इत्यस्य एवं पूर्वपीठिका वर्तते इत्थं न चिन्तनीयं भो एतावता भवते उक्तं विषयता सम्बन्धेनापि कार्यकारणभावः स्वीकर्तव्यः इदानीं भवान् वदति कथं अयं सम्बन्धो न भवति इति न धर्मितावच्छेदकता सम्बन्धेनापि कार्यकारणभावः स्वीकर्तव्यः इत्यत्र आवश्यकतां प्रदर्शयति तदर्थम् इयं पूर्वपीठिका वर्तते धर्मितावच्छेदकतायाः तादृश पदार्थोपस्थित्यादिरूपसामग्र्याः कार्यतावच्छेदकत्वं नास्ति कार्यतावच्छेदकं तु किं तादृश शाब्दबुद्धित्वं धर्मितावच्छेदकतायाः तत् कार्यतावच्छेदक संसर्गता विरहेपि द्रव्यत्वादनिष्ठायाः तत् कार्यतावच्छेदक धर्मघटकत्वात् इयं कार्यतावच्छेदक धर्मघटिकीभूता भवति द्रव्यत्वावच्छिन्न विशेष्यक शाब्दबोधः इति भवान् वदति खलु घटप्रकारक द्रव्यत्वावच्छिन्न विशेष्यकः शाब्दबोधः कार्यतावच्छेदकं द्रव्यत्वावच्छिन्न विशेषक घटत्वावच्छिन्न प्रकारक शाब्दबुद्धित्वं तत्र एतादृशाया शाब्दबुद्धित्वरूपः धर्मः तस्य घटकं भवति धर्मितावच्छेदकः न तु कार्यतावच्छेदिका भवति न तु कार्यतावच्छेदकसम्बन्धः तादृशसामग्र्याश्च आत्मनिष्ठप्रत्यासत्या द्रव्यत्वावच्छिन्न विशेष्यक घटत्वावच्छिन्नादि अभेद बुद्धित्वरूप स्वीय कार्यतावच्छेदकावच्छिन्नोत्पत्तिरेव व्याप्यतया इयं सामग्री किं करोति इयं सामग्री समवायेन द्रव्यत्वावच्छिन्न विशेष्यक घटत्वावच्छिन्न प्रकारकं शाब्दो अभेद सम्बन्धेन घटत्वावच्छिन्न प्रकारकं शाब्दबोधमेव जनयति यद् मया उक्तं पूर्वं तदेव उच्यते तादृशसामग्र्याश्च आत्मनिष्ठप्रत्यासत्या नाम समवायेन उपस्थितिः समवायेन शाब्दबोधः आत्मनिष्ठप्रत्यासत्या द्रव्यत्वावच्छिन्न विशेष्यक घटत्वावच्छिन्न अभेद बुद्धित्वरूप स्वीय कार्यतावच्छेदकावच्छिन्नोत्पत्तिरेव व्याप्यतया इयं सामग्री कस्य व्याप्या समवायेन द्रव्यविशेषक अभेद संबंधेन घटप्रकारक शाब्दबोधस्य व्याप्या इयं सामग्री कार्यं व्यापकं कार्यं कारणं व्याप्यम् अतः इयं या योग्यता ज्ञान रूपा सामग्री वर्तते सा च एतादृश शाब्दबुद्धेः व्याप्या समवायेन न तु धर्मितावच्छेदकता सम्बन्धेन आत्मनिष्ठप्रत्यासत्येव कार्यकारणभावः वर्तते इत्यर्थः तादृशसामग्र्याश्च इदं गृहीतं सैकत मया बहु कालात् न पृष्टः भवान् नाम आत्मनिष्ठप्रत्यासत्यात् कार्यकारणभावः प्रदर्शितः अस्ति पूर्वं यद् आपादकम् उक्तं या सामग्री अत्र अस्ति आपादिका इति उक्तं तस्याः सामग्र्याः विषये उच्यते अस्याः सामग्र्याः कार्यं किं समवायेन द्रव्यविशेष्यक घटप्रकारक बोधः न तु धर्मितावच्छेदकता सम्बन्धेन धर्मितावच्छेदकता सम्बन्धेन द्रव्यत्व विशेष्यक अभेद सम्बन्धेन घटप्रकारक शाब्दबोधः इदानीं धर्मितावच्छेदकता सम्बन्धेन शाब्दबोधः कुत्र उत्पद्येत द्रव्यत्वे तर्हि कथमस्ति उपस्थितिस्तु वर्तते कुत्र आत्मनि समवायेन सा द्रव्यत्वे धर्मितावच्छेदकता सम्बन्धेन शाब्दबोधं न उत्पादयति अयं न क्लुप्तः कार्यकारणभावः इदानीं भवता आपाद्यते क्लुप्तः कार्यकारणभावस्तु कः समवायेन उपस्थितिः समवायेन शाब्दबोधं जनयति इत्येव तर्हि पूर्वं प्रतिपादितः यः नाम विषयनिष्ठप्रत्यासत्या यः कार्यकारणभावः सः किं न युक्तः वा युक्त एव युक्तः इदानीं किं मया अविवेकपूर्वम् उक्तं धर्मितावच्छेदकता सम्बन्धेन कार्यकारणभावोऽपि स्वीकर्तव्यः इति यः वदति तस्य मतम् एतावता दृढतया न उपस्थापितमस्माभिः एतैः किमर्थं धर्मितावच्छेदकता सम्बन्धेन कार्यकारणभावः स्वीकर्तव्यः आवश्यकता का
विषयनिष्ठ प्रत्यासत्या विषयता संबंधेन वस्तु अयम शाब्दबोधः पदार्थोपस्थिति विषयता संबंधेन द्रव्ये वर्तते अथवा विषयता संबंधेन द्रव्ये शाब्दबोधः जायते विषयता संबंधेन घटे वर्तते उपस्थितिः अथवा विषयता संबंधेन घटे शाब्दबोधः जायते इत्येव विषयनिष्ठ प्रत्यासत्या कार्यकारणभावः प्रसिद्धः द्रव्यत्वे धर्मितावच्छेदकता संबंधेन जायते इत्यस्य अर्थः कथं गृहीतः पश्यतु अयं शाब्दबोधः केवल विशेषतावच्छेदकता इति नोच्यते सम्पूर्णमपि घटत्वावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन अयं शाब्दबोधः द्रव्यत्वे जायते तर्हि धर्मितावच्छेदकता संबंधेन शाब्दबोधं प्रति योग्यताज्ञानं कारणं पदार्थोपस्थितिः कारणम् इति एतावता कार्यकारणभावः न क्लुप्तः वर्तते आम् नाम कार्यकारणभावम् अग्रे व्यवस्थापयिष्यति कुतः योग्यताज्ञानस्य एतादृशं कारणत्वं स्वीकर्तव्यम् इति अग्रे चिन्तयिष्यति तस्य इयं पूर्वपीठिका अयं ग्रन्थकाराणां रीतिर्भवति सिद्धमर्थं ईषत् इदं न सम्भवति इति आक्षिप्य किञ्चित् लघु आपादकमादाय आक्षिप्य अनन्तरं तस्य आपादकं यद्यद् भवति तत् सर्वं वदन्ति तादृशसामग्र्याश्च आत्मनिष्ठप्रत्यासत्या द्रव्यत्वावच्छिन्न विशेष्यक घटत्वावच्छिन्नादि अभेदबुद्धित्वरूप स्वीय कार्यतावच्छेदकावच्छिन्नोत्पत्तेरेव व्याप्यतया व्याप्य व्यापक भावः गृहीतः खलु कार्यं व्याप्यं कारणं व्यापकम् इति कार्यं व्यापकं वक्तव्यं सामग्री व्याप्य तादृश सामग्र्याश्च व्याप्यतया इति अन्वयः पश्यतु भवतां पुस्तकमस्ति खलु आमस्ति तादृश सामग्र्याश्च कार्यतावच्छेदकावच्छिन्नोत्पत्तेः व्याप्यतया अतः सामग्र्याः व्याप्यत्वं कार्यस्य व्यापकत्वं नाम यत्र सामग्री भवति तत्र कार्यम् अवश्यं जायते यदा धूमाधिकरणे पर्वते मन्दिरनास्ति इत्यभावः न लभ्यते अतः मन्दिरव्यापकः खलु तद्वदेव यत्र समवायेन पदार्थोपस्थित्यादिघटिता सामग्री वर्तते तत्र समवायेन शाब्दबोधो नास्ति इत्यभावः न लभ्यते एवं खलु अभेदोत्तरक्षणे अवश्यं कार्यं जायते अतः कार्यस्य व्यापकत्वं कारणस्य व्याप्यत्वं सामग्र्याः व्याप्यत्वं तादृशसामग्र्याश्च आत्मनिष्ठप्रत्यासत्या द्रव्यत्वावच्छिन्न विशेष्यक घटत्वावच्छिन्नादि अभेदबुद्धित्वरूप स्वीय कार्यतावच्छेदकावच्छिन्नोत्पत्तेरेव व्याप्यतया घटत्वादौ धर्मितावच्छेदकता संबंधेन घटत्वावच्छिन्न अभेदबोधापादकत्वं न संभवति तर्हि भवता या सामग्री भवता उक्ता द्रव्यं घट इत्यत्र स्थले या सामग्री उक्ता सा सामग्री स्वकार्यं प्रति व्याप्या भवति स्वकार्य नियता भवति कार्यान्तरं प्रति न नियता सा किं कार्यं प्रति नियता द्रव्यत्वावच्छिन्न विशेष घटत्वावच्छिन्न प्रकारक बोधं प्रति सा नियता अतः तमेव बोधं जनयेत् तत्र या प्रसिद्धा सामग्री तादृश सामग्र्या प्रकृते शाब्दबोधः घटो घट इत्यत्र शाब्दबोधः आपादयितुं न शक्यते तादृश सामग्र्याश्च व्याप्यतया घटत्वादौ धर्मिता स्वीय कार्यतावच्छेदकावच्छिन्नोत्पत्तेरेव व्याप्यतया स्वीयं यत् कार्यतावच्छेदकं तदवच्छिन्नोत्पत्तिं प्रत्येव सा सामग्री व्याप्य नियता अतः स्वीयं कार्यतावच्छेदकावच्छिन्नमेव जनयेत् न तु अन्यदीयं जनयेत् अतः घटो घट इत्यत्र तु सा सामग्री नास्ति द्रव्यत्वाद्यवच्छिन्न पदार्थोपस्थितिर्नास्ति अतः घटो घट इत्यत्र तादृशशाब्दबोधः घटत्वावच्छिन्न अभेद संबंधावच्छिन्न प्रकारता निरूपित विशेषतावच्छेदकता संबंधेन शाब्दबोधः आपादयितुं न शक्यते गृहीतं वा आमाम् इति वाच्यं योग्यताज्ञानस्य धर्मितावच्छेदकं निवेश्य तद्भेदेन अनन्तकारणताकल्पनमपेक्ष्य
लाघवात् धर्मितावच्छेदकता संबंधेन शाब्दबुद्धौ तादृश संबंधेन धर्मितावच्छेदकम् अनिवेश्य हेतुता कल्पनस्यैव युक्तत्वात्। एकः विषयः वर्तते। इदानीं आचार्य समयः एकवारं द्रष्टव्यः। दशोत्तरचतुर्वादनम्। अत्रैव अद्य तिष्ठामः, यतोहि कालः सम्पन्नः अस्ति। इतः श्वः वयं पठामः। आम्, इदं चिन्तयन्तु, अग्रे अहं पुनः एकं चिन्तयति चेत् अग्रे स्पष्टं भवति इतोपि। हा, अद्य विलम्बितं, क्षन्तव्यः। अस्तु अस्तु। तर्हि श्वः त्रिवादनात्। पूर्वं सिद्धो भूयैव आसने उपविष्टः, उपविष्टस्य मम निद्रा आगता। एवम्। अत एव मया चिन्तितं किं जातं, दूरवाणीं करोमि। भवता सम्यक् कृतं, दूरवाणी कृता, अन्यथा कालः गत एव स्यात्। अस्तु, तर्हि एवं स्यात् तर्हि अहं पुनः दूरवाणीं करिष्यामि, चिन्ता न। अवश्यम् अवश्यम्। अस्तु, नमो नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय